संरक्तगन्धानुलिप्ताङ्गं रत्नपुष्पेषु पूजितं भक्तानुगम्भीरं देवं जगत्कारणमुद्यतमाविर्भूतं च सृष्ट्यादौ प्रकृते प्रसादपरम् एवं ध्यायति अनित्यं स योगिनम्र नमो व्रतपते नमो गणपते नमः प्रमथपते नमस्ते अस्तु लंबोदराय एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः। ओं श्रीं ह्रीं क्लीं ग्लौं गं गणपतये वरवरद सर्वजनमे वसमनाय स्वाहा। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात्। ओं भूर्भुवः स्वः भगवते सिद्धि बुद्धि सहित श्रीमन्महागणाधिपतये नमः। एवं भूर्भुवः स्वः अभिषेकस्नानीय जलं समर्पयामि। ओम सहस्रशीर्षः पुरुषः सहस्राक्षः सहस्रपादः सभूमिघ्नो सर्वतस्पृतवाद्यतिष्ठदशाङ्कुलं पुरुष एवेदघ्नो सर्वं जद्भूतं जश्च भाव्यं उतामृतत्वशेषानो जदन्येनाधिरोहति एतावानस्य महिमातो ज्यायांश्च पुरुषः पादोस्य विश्वा भूतानि त्रिपादस्यामृतं दिवि त्रिपार्दोर्ध्वउदेत पुरुषा पादोस्या भवत् पुनः ततो विख्वन् व्यग्रामशासनानसने अभि ततो विराड जायत विराजो अधिपूरुषा सजातो अत्यरिचत पश्चात् भूमिमधो पुरा तस्मात् जग्नाः सर्वभूतः सम्प्रतं बृहदाज्यं पशुस्तांश्चक्रे वायव्या नारण्या ग्राम्यास्तजे तस्मात् जग्नाः सर्वभूतरचः सामानि जग्निरे छन्दा घुषि जग्निरे तस्मात् जजु तस्मात् जायत तस्मात् दस्वा जायन्त जे केचो भयादतः गावो अजग्निरे तस्मात् जाता जावय तम जग्नं बरीखि प्रोक्षन् पुरुखं जातमग्रदः तेन देवाय जन्त साध्या रेखयश्च जे जत्पुरुखं व्यदधु कतिधा व्यकल्पयन्न मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरु तदस्य जद्वैश्यापद्भ्याकुशूद्रो अजायत चन्द्रमा मनसो जात चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षघोषेष्णोद्योः समवर्तत पदभ्यां भूमिर्दिशः श्रोत्रा तथा लोकान् कल्पयन् जत्पुरुषेण विखादेवा जग्नमतन्वत वसन्तोऽस्यासीद्दाज्यङ्घ्रिः